ओम नारायणाय नमः, ओम माधवाय नमः, ओम केशवाय नमः। आचम्य पूजा। ओम नारायणाय नमः, माधवाय नमः, केशवाय नमः। आचम्य हस्तं प्रक्षाल्य हाथ हाँ पी लो तो हाथ। ओम नारायणाय नमः, माधवाय नमः, केशवाय नमः। आचम्य। ओम नारायणाय नमः, माधवाय नमः, केशवाय नमः। आचम्य। ओम नारायणाय नमः, माधवाय नमः, केशवाय नमः। आचम्य हस्तं प्रक्षाल्य हाथ। अब तऽ कनि धिया पुता कनि बुझतै कि नहि केना पूजा होइ छै, नहि बुझलियै। ओम नारायण नमः, माधवाय नमः, केशवाय नमः। आचम्य हस्तं प्रक्षाल्य हाथ धो लो। भस्म करे भस्म लगाओ वहाँ। ताम ताम यो प्रस्यम ये लगा दिया। चलो रक्षैमाचलमाचलः। रोहित आरो भद्राः क्रतवो यान्तु विशतो दधासो अपरिताश बुद्विदः देवानो यथा सद्मधेशन्न प्रायुवो रसितारो दिवे दिवे देवानां भद्रासुमतृतीयतां देवानाध्वं रात्रिरभिनो निपततां देवानाध्वं सखमुपसे दिवानयायुः प्रतिरन्तु जीवसे तान् पूर्वयान् विदाहूमहे वयं दक्षमसिधं मयव्रणं समसिना सरस्वतीनः शुभगामस्कर्तः तन्नो वातो मयो भुवातु भेकदं तन्माता पृथिवी तद्विता तु तद्ग्रामाणः सोमसुतो मयो भुवस्तानमूर्धै दधातनं स्वसन इन्द्रो बृहस्रवाः स्वसनः पूषा विश्ववेदाः स्वसनसारक्षो हरिषणेमि स्वसनो बृहदादुपय पृथिव्यां पयोखरीषु पयो दिव्यां प्रक्षेपयो धाकुरु प्रजाभ्यो वयन्नः पशुभ्यः सुशान्तिर्भवतु संकीर्तनं तेष्या कविजो वर्णगणकः लम्बोदरः। तुम्हारा हिंसा दो दे दिए पेन पंडित जी को। उस इसलिए हाथ में किस द्रव्य एक खुला ये दिया नीचे हाथ लगा। ओम विष्णु विष्णु नमः परमात्मने विष्णुराज्ञा प्रवर्तमानस्य अस्य मृदुते प्रार्थे श्वेतवाराह कल्पे जम्बूद्वीपे भरतखंडे भारतवर्षे आर्दावतम प्रदेशे बौद्धावतारे 2073 संवत्सरे सौम्यनाम संवत्सरे सूर्य उत्तरायणे मंगलप्रदे मासानामुत्तमे मासे माघे मासे शुभे शुक्ले पक्षे पंचम्यां तिथौ की खै पंचम्यां तिथौ बुधवासराणितायाम् अमुक गोत्रोत्पन्नोहम गोत्र कश्यप गोत्रोत्पन्नोहम अमुक नामना अपना नाम लिया मनोज कुमार सपत्निकोहम सपरिवारोहम सपुत्रोहम आयु आरोग्यता प्रत्यक्षम स्थिर लक्ष्मी प्राप्ता प्राप्त लक्ष्मी प्राप्ता प्राप्त लक्ष्मी चिरकाल संरक्षणार्थम सकल कामना सिद्ध्यर्थम सकल मनोरथ सिद्ध्यर्थम सर्वग्रह दोष निवारणार्थकम काल सर्पस्य योगी योगिनी काल सर्पस्य योग कर्म निवारणार्थम कर्मणि कर्म हेतुर्भू श्याम सदा शिवस्य गणेश नाम्बिका पूजनम नंदीश्वरादीनां पूजनम श्याम सदा शिवस्य दुर्गधारया पूजनम कर्म अभिषेक कर्म तुभ्यम अहम करिष्ये। छोड़ दीजिए। अभी लोटा लिअ, अब जल से स्नान करऽ पड़ै गणेश जी। अभी सबटा पूजा है जेना होइत जेतै तेना करैत जेबै सबटा सामान सब। जल से स्नान गणेश जी के पहिले। ओम गणानन्त्वा गणपति गंगवामहे प्रियानन्त्वा बृहंसो मम आहम राजा गणपते नमः। पंचामृत से अब एकरा फूल से पंचामृत। ओम पंचरतः सरस्वती भिरसा तेना भजता पंचामृतानं सर्पां गणाधिपते नमः। फिर जल से सुधबाला श्रम सुधबालो मयिबाला श्वेतारपाजन्या सुधोदक स्नानं सर्पामि। ओम गणाधिपते नमः। बस ओम वससुवासा पर्यायमाना प्रधन्तवासा कव्यं देवाः इदं वस्त्रं सर्पामि। ओम गणाधिपते नमः। तिलक लगाओ। ओम गन्ध्वारां धासं हाँ। ओम गन्ध्वारां धासं पुष्टां स्मृतानां तां नितिलकं सर्पामि। ओम गणाधिपते नमः। अक्षत चावल अक्षन्नमीदन्तते अक्षतां समर्पयामि। ओम गणाधिपते नमः। पुष्प ओम पुष्पं जाता प्रभथा विशतां पुष्पाणि सर्पामि। गणाधिपते नमः। पुष्माल्यं माल्यादीनि सुगन्धेन माल्यादीनि प्रभुः मया हिकार पुष्पाणि गृहाण पुष्माल्यं सर्पामि। गणाधिपते नमः। बिल्पत्रं नभो बिल्वनेचकवचिने च नभो वर्मिणे च बिल्पत्रं सर्पामि। गणाधिपते नमः। दुर्वा ओम काण्डात् काण्डात् पुहन्ति वृक्षस्य इदं दुर्वां कुरं सर्पामि। ओम गणाधिपते नमः। समीपत्रम् अमङ्गलानां च शमने अमंगलानां च शमनी शमनी च दुष्कृतां धन्यततं समीपत्रं सर्पामि। ओम गणाधिपते नमः। जल में चम्मच लिया। एतानि गंध पुष्प धूप दीप धूप दीप एतानि गंध पुष्प धूप दीप तांबूल थाभाग नानाविध विद्यानि गणाधिपते नमः। आचमन नीचे नीचा इदमाचमनीयम्। ओम गणाधिपते नमः। पुष्प ले हाथ में। ओम गजाननं भूतगणाधिसेवितं कपित्थजम्बू फलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा नमस्कारं करोमि प्रणमामि। ओम गणाधिपते नमः। जल सा फिर नंदी के स्नान करो। अद्वैसंवृता पृथिवीरशास्त्र विश्वकर्मा भूतदाता सदाधार कस्मै देवाय अभिधामदेवां नन्दीश्वराय नमः। पंचामृत ओम पंचरतः सरस्वती भ्रसा तेना भवितः पंचावस्तानं सर्पामि। ओम नन्दीश्वराय नमः। पंचावस्तानान्ते शुद्धजल से ओम सुधबाला सर्वशुद्धबालो मयिबाला श्वेतारुपाजन्यः सुधोदकस्नां सर्पामि। ओम नन्दीश्वराय नमः। प्रदानान्ते वससुवासा पर्यायमाना पदन्तवास कव्यं देवाः दं वस्त्रं सर्पामि। ओम नन्दीश्वराय नमः। तिलक ओम गन्ध्वारां व्यासं तिलकं सर्पामि। ओम नन्दीश्वराय नमः। तिलकं गन्ध्वारां तिलकं सर्पामि। नन्दीश्वराय नमः। अक्षतं चावलक्षणमिदं सर्पामि। ओम नन्दीश्वराय नमः। पुष्पम् ओम पुष्पं जाता प्रभता विशतमता जता पुष्पाणि सर्पामि। नन्दीश्वराय नमः। पुष्माल्यं माल्यादीनि सुगन्धेनि माल्यादीनि विभो मया हतानि पुष्पाणि गृहाण पुष्माल्यं सर्पामि। बिल्वत्रं नभो बिल्वने च कवचिने च नभो वर्मिणे च वृक्षिणः बिल्वत्रं सर्पामि। नन्दीश्वराय नमः। दुर्वां कुरं काण्डात् काण्डात् पुहन्त वृक्षस्य इदं दुर्वां कुरं सर्पामि। नन्दीश्वराय नमः। अमङ्गलानां च शमनी शमनी च दुष्कृतां धन्यऋतं समीपत्रं समये ओम समीपत्रं सर्पामि। ओम नन्दीश्वराय नमः। जल एवं एतानि गन्धपुष्पधूपदीपताम्बूलधाभाग नानाविधनैवेद्याग्नि ओम नन्दीश्वराय नमः। आचमनीयमाचमनीयं पानाय स्वाहा व्यानिः ऐथं निच्छामि इदं पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा जनसं नन्दीश्वराय नमः। फूल लगाकर नमस्कार। ओम मध्वः संवृतः पृथिवीरशास्त्रभूतदाता सदाधार कस्मै देवाय अभिधा विधेय नमस्कारं करोमि प्रणमामि। ओम नन्दीश्वराय नमः। अक्षत पुष्प चावल फूल लिया। ओम मध्वः संवृतो मादस्य बृहस्पतिमादतां भूपतिष्ठः। ओम भूर्भुवस्व ओम नन्दीश्वर वीरभद्र यागक्ष यतिष्ठ वीरभद्राय नमः। अब जल से नंदी सदानंद के स्नान करो जल से। ओम एतानि पादमयमाना संपद्यति कुमारा विष्खाय वा तन्न इंद्रो बृहस्पतिरदिति सर्वक्षतो विश्वाहा सर्वक्षतो नमस्कारं कुरु प्रणमामि। ओम सदाननाय नमः। पंचामृत। ओम पंचरदा संसदि विरसा तेनावृतः पंचामृष्टानं सर्पयामि। ओम सदानदाय नमः। पंचामृष्टानान्ते शुद्धजलं शुद्धबाला सर्वसिद्धबालो मयुबाला श्वेतानुवासुतदस्रानं सर्पयामि। ओम सदानदाय नमः। सृष्टानान्ते वस्त्रं मम ससुवासः पर्यायमाना प्रदन्तवासः वस्त्रं सर्पयामि। सदानदाय नमः। तिलक मम गद्वारां दासं पुष्टां कृष्णभूतानां तां सदानन। 6टा मुख हिनकर सब ठाम दियौ ने देखबियौ 6टा मुख सदानंद छथिन। चलू कोनो बात नहीं, जतन हो जाए। हाँ, अक्षत चावल। ओम अक्षर तक्षम सर्पयामि। ओम सदाननाय नमः। देखै छियै वएह ऊपरमे सदानंद छथिन ओ कार्तिक के। हाँ। ओम ओम दान पुष्पाणि। ओम सदाननाय नमः। पुष्माल्यं माल्यादीनि सुगन्धीनि माल्यादिपुष्माल्यं सर्पां सदाननाय नमः। बिल्पत्रं नमो बिल्वने च कवचने च नमो बर्वणे च सर्पत्वं सर्पां सदाननाय नमः। दुर्वाङ्कुरं काण्डात् काण्डात् तुहन्त दुर्वाङ्कुरं सर्पां सदाननाय नमः। समीपत्रम् अमंगलानां च शमनी शमनी च दूषितां गन्धसौत्रं सर्पां सदाननाय नमः। जल एतानि गन्धपुष्पधूपदीप ताम्बूल यथा भागदानाविधरे विद्यानि। ओम सदाननाय नमः। इदमाचमनीयं पाराय स्वाहा व्याराय स्वाहा उदाराय स्वाहा स्वाराय स्वाहा इदमाचमनीयं जलं सदाननाय नमः। पुष्पलता नमस्कार। ओम यद्रवाणा संपतति कुमारा विशखायिवः तन्न इन्द्रो बृहस्पति रदतिः सर्वयक्षतु विश्वाहा सर्वयक्षतु अभिदाता प्रमथा विशतेमुता दशता तं बहिर्खिं पुरुषं नमस्कारं कुरु प्रणमामि। सदाननाय नमः। स्कन्दाय नमः। चावलपुर अक्षत पुष्प। ओम मनोज्योति कुबेरदं दाता प्रमथा मनोज्योति दुःखतामाजस्य बृहस्पतिर्माजतां कुबेरं दाता प्रमथा विषयो मुर्वस्व कुबेरयः गक्षय तिष्ठ कुबेराय नमः। हिरण्य। ओम मनोज्योति दुःखतामाजस्य बृहस्पति ओम अश्वे स्वाहा वसवे स्वाहा पृथ्वे स्वाहा प्रजस्वे स्वाहा प्रजापते वदामुर्जाय स्वाहा मधुताधिपते स्वाहा। ओम मुर्वस्व। ओम कुबेरकृतमुखाय नमः। अब जल लगा गौरी के।